श्रीविष्णुरक्षास्तोत्रम् अथवा केशवाद्येस्तु रक्षाम् कुर्यात् प्रयत्नतः। केशवः पातु पादौ मे जङ्घे नारायणोऽवतु। माधवो मे कटिम् पातु गोविन्दो गुह्यमेव च। नाभिम् विष्णुश्च मे पातु जठरम् मधुसूदनः। ऊरो त्रिविक्रमः पातु हृदयम् पातु मे नरः। श्रीधरः पातु कण्ठम् च हृषीकेशो मुखम् मम। पद्मनाभस्तनौ पातु शीर्षम् दामोदरोऽवतु। एवम् विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूता वेतालग्रहराक्षसात्। पुनर्निर्निसत्प्रयतनेन ध्यानम् कुर्वन् समाहितः। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः। ऊर्ध्वमिन्दीवरः श्यामो माधवस्तु गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हरधृग्विष्णुः पद्मकिञ्जलकमसन्निभः। आग्नेय्यामरविन्दाक्षो मुसले मधुसूदनः। त्रिविक्रमः खड्गपाणिर्नैऋत्याम् ज्वलनप्रभः। वायव्याम् माधवो वज्री तरुणादित्यसन्निभः। एशान्याम् पुण्डरीकाक्ष्यः श्रीधरः पट्टिषायुधः। विद्युतप्रभो हृषीकेश ऊर्ध्वे पातु समुद्गरः। अधश्च पद्मनाभो मे सहस्रांशुसमप्रभः। सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः। इन्द्रगोपप्रभः पायात् आशहस्तोपराजितः। स बाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः। एवम् सर्वत्र निश्छिद्रम् नाम 12 पञ्जरम्। प्रविष्टोऽहम् न मे किञ्चिद भयमस्ति कदाचन। एवम् रक्ष्या विधायाथ दुर्धर्षो जायते नरः। सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवम् विधिर्मतः। श्रीविष्णुकवचस्तोत्र शान्ताकारम् भुजगशयनम् पद्मनाभम् सुरेशम्। विश्वाधारम् गगनसदृशम् मेघवर्णम् शुभाङ्गम्। लक्ष्मीकान्तम् कमलनयनम् योगिभिर्ध्यानगम्यम्। वन्दे विष्णुम् भवभयहरम् सर्वलोकैकनाथम्। मेघश्यामम् पीतकौशेयवासम् श्रीवत्साङ्गम् कौस्तुभोद्भासिताङ्गम्। पुण्योपेतम् पुण्डरीकायताक्ष्यम् विष्णुम् वन्दे सर्वलोकैकनाथम्। शशङ्खचक्रम् सकिरीटकुण्डलम् सपीतवस्त्रम् सरसेरुहेक्षणम्। सहारवक्षस्थलशोभिकौस्तुभम् नमामि विष्णुम् शिरसा चतुर्भुजम्। ॐ पूर्वतो माम् हरिः पातु पश्चात् श्रीः सदक्षिणे। श्रीकृष्ण उत्तरे पातु श्रीगो विष्णुश्च सर्वशः। ऊर्ध्वम् मे नन्दनी पातु अधस्तात् सारङ्भृत सदा। पादौ पातु सरोजाङ्गे अङ्गे पातु जनार्दनः। जानुनी मे जगन्नाथ उरु पातु त्रिविक्रमः। गुह्यम् पातु हृषीकेशः पृष्ठम् पातु ममाव्ययः। पातु नाभिम् ममानन्तः कुक्ष्यम् राक्षसमर्दनः। दामोदरो मे हृदयम् वक्ष्यः पातु नृकेशरी। करौ मे कालियारातिः भुजो भक्तार्थिभञ्जनः। कण्ठम् काराम्बुदश्यामः स्कन्धौ मे स्कन्समर्दनः। नारायणो मे व्यान्नासाम् कर्णो मे च प्रभञ्जनः। कपालम् पातु वैकुण्ठः जिह्वाम् पातु दयानिधिः। हास्यम् दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः। ध्रुवौ मे पातु भूमा च ललाटम् मे सदाच्युतः। मुखम् मे पातु गोविन्दः शिखाम् गरुडवाहनः। माम् शेषसायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः। पिशाचग्निज्वरेभ्यो माम् आपदिभ्यो वतु माधवः। सर्वेभ्यो दुरितेभ्यश्च पातु माम् पुरुषोत्तमः। इदम् श्रीविष्णुकवचम् सर्वमङ्गलदायकम् सर्वरोगप्रशमनम् सर्वशत्रुविनाशनम्। एवम् जजापयत्तत्काले स्यात्परश्चाक्षरम् परम्। त्रिसन्ध्यम् यः पठेच्छुद्धः सर्वत्र विजयी भवेत्। श्रीविष्णुमायास्तोत्र नमो देव्यै महाकाल्यै देवक्यै च नमो नमः।
महालक्ष्मे विष्णुमात्रे राधादेव्यै नमो नमः रेवत्यै पुष्पवत्यै च स्वर्णवत्यै नमो नमः कामाक्ष्यायै च मायायै नमो मात्रे नमो नमः महावातप्रभावेन महामेघवरेण च जलधाराभिरुग्राभिर्भयम् जातम् हि दारुणम् तस्माद्भयाद् भैरवे त्वमस्मान् सरक्ष किङ्करान् तदा प्रसन्ना सा देवी जलम् शान्तम् तया कृताम् अथवा केशवाद्यैस्तु रक्षाम् कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिम् पातु गोविन्दो गुह्यमेव च नाभिम् विष्णोश्च मे पातु जठरम् मधुसूदनः ओरो त्रिविक्रमः पातु हृदयम् पातु मे नरः श्रीधरः पातु कण्ठम् च हृषीकेशो मुखम् मम पद्मनाभस्तनो पातु शीर्षम् दामोदरोऽवतु एवम् विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूता वेतालग्रहराक्षसात् पुनर्निर्निसत्प्रयतनेन ध्यानम् कुर्वन् समाहितः पुरस्तात् केशवः पातो चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरः श्यामो माधवस्तो गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वे चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकमसन्निभः आग्नेय्यामरविन्दाक्षो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्याम् ज्वलनप्रभः वायव्याम् माधवो वज्री तरुणादित्यसन्निभः एशान्याम् पुण्डरीकाक्ष्यः श्रीधरः पट्टिषायुधः विद्युतप्रभो हृषीकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशुसमप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः स बाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः एवम् सर्वत्र निश्छिद्रम् नाम 12 पञ्जरम् प्रविष्टोऽहम् न मे किञ्चित् भयमस्ति कदाचन एवम् रक्ष्या विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरेर्मन्त्र वर्गेष्वेवम् विधिरमतः श्रीविष्णुरक्षास्तोत्रम् अथवा केशवाद्येस्तु रक्षाम् कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिम् पातु गोविन्दो गुह्यमेव च नाभिम् विष्णुश्च मे पातु जठरम् मधुसूदनः ओरो त्रिविक्रमः पातु हृदयम् पातु मे नरः श्रीधरः पातु कण्ठम् च हृषीकेशो मुखम् मम पद्मनाभस्तनौ पातु शीर्षम् दामोदरोऽवतु एवम् विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूता वेतालग्रहराक्षसात् पुनर्निर्निसत्प्रयतनेन ध्यानम् कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरः श्यामो माधवस्तो गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वे चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकमसन्निभः आग्नेय्यामरविन्दाक्षो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्याम् ज्वलनप्रभः वायव्याम् माधवो वज्री तरुणादित्यसन्निभः एशान्याम् पुण्डरीकाक्ष्यः श्रीधरः पट्टिषायुधः विद्युतप्रभो हृषीकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशुसमप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः स बाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः एवम् सर्वत्र निश्छिद्रम् नाम 12 पञ्जरम्
प्रविष्टोऽहम् न मे किञ्चिद भयमस्ति कदाचन एवम् रक्ष्या विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवम् विधिरमतः श्रीविष्णुकवच स्तोत्र शान्ताकारम् भुजगशयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगनसदृशम् मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनम् योगिभिर्ध्यानगम्यम् वन्दे विष्णुम् भवभयहरम् सर्वलोकैकनाथम् मेघश्यामम् पीतकौशेयवासम् श्रीवत्साङ्गम् कौस्तुभोद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकायताक्ष्यम् विष्णुम् वन्दे सर्वलोकैकनाथम् शशङ्खचक्रम् सकिरीटकुण्डलम् सपीतवस्त्रम् सरसेरुहेक्षणम् सहारवक्षस्थलशोभिकौस्तुभम् नमामि विष्णुम् शिरसा चतुर्भुजम् ॐ पूर्वतो माम् हरिः पातो पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातो श्रीगो विष्णुश्च सर्वशः ऊर्ध्वम् मे नन्दनी पातो अधस्तात् सारङ्भृत सदा पादौ पातु सरोजाङ्गे अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथ उरो पातु त्रिविक्रमः गुह्यम् पातु हृषीकेशः पृष्ठम् पातु ममाव्ययः पातु नाभिम् ममानन्तः कुक्ष्यम् राक्षसमर्दनः दामोदरो मे हृदयम् वक्ष्यः पातु नृकेशरी करौ मे कालियारातिः भुजो भक्तार्थिभञ्जनः कण्ठम् कालाम्बुदश्यामः स्कन्धौ मे स्कन्समर्दनः नारायणो मे व्यान्नासाम् कर्णो मे च प्रभञ्जनः कपालम् पातु वैकुण्ठः जिह्वाम् पातु दयानिधिः हास्यम् दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः ध्रुवौ मे पातु भूमा च ललाटम् मे सदाच्युतः मुखम् मे पातु गोविन्दः शिखाम् गरुडवाहनः माम् शेषसायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचग्निज्वरेभ्यो माम् आपदिभ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु माम् पुरुषोत्तमः इदम् श्रीविष्णुकवचम् सर्वमङ्गलदायकम् सर्वरोगप्रशमनम् सर्वशत्रुविनाशनम् एवम् जजापि यत्तत्काले शात्परश्चाक्षरम् परम् त्रिसन्ध्यम् यः पठेच्छुद्धः सर्वत्र विजयी भवेत् श्रीविष्णुमायास्तोत्र नमो देव्यै महाकाल्यै देवक्यै च नमो नमः महालक्ष्म्यै विष्णुमात्रे राधादेव्यै नमो नमः रेवत्यै पुष्पवत्यै च स्वर्णवत्यै नमो नमः कामाक्षायै च मायायै नमो मात्रे नमो नमः महावातप्रभावेन महामेघवरेण च जलधाराभिरुग्राभिर्भयम् जातम् हि दारुणम् तस्माद्भयाद्भैरवी त्वमस्मान् सरक्ष किङ्करान् तदा प्रसन्ना सा देवी जलम् शान्तम् तया कृताम् अथवा केशवाद्येस्तो रक्ष्याम् कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिम् पातु गोविन्दो गुह्यमेव च नाभिम् विष्णोश्च मे पातु जठरम् मधुसूदनः ओरो त्रिविक्रमः पातु हृदयम् पातु मे नरः श्रीधरः पातु कण्ठम् च हृषीकेशो मुखम् मम पद्मनाभस्तनौ पातु शीर्षम् दामोदरोऽवतु एवम् विन्यस्य चाङ्गेषु जपकाले तु साधकः गिर्भजो जायते भूता वेतालग्रहराक्षसात् पुनर्निर्निसत्प्रयतनेन ध्यानम् कुर्वन् समाहितः पुरस्तात् केशवः पातो चक्रे जाम्बोनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमोतसन्निभः ऊर्ध्वमिन्दीवरः श्यामो माधवस्तो गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकमसन्निभः आग्नेय्यामरविन्दाक्षो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्याम् ज्वलनप्रभः वायव्याम् माधवो वज्री तरुणादित्यसन्निभः ईशान्याम् पुण्डरीकाक्ष्यः श्रीधरः पट्टिषायुधः
विद्युतप्रभो हृषीकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः स बाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः एवम् सर्वत्र निश्छिद्रम् नाम 12 पञ्जरम् प्रविष्टोऽहम् न मे किञ्चिद भयमस्ति कदाचन एवम् रक्ष्या विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरेर्मन्त्र वर्गेष्वेवम् विधिरमतः श्रीविष्णुरक्षास्तोत्रम् अथवा केशवाद्येस्तु रक्षाम् कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिम् पातु गोविन्दो गुह्यमेव च नाभिम् विष्णुश्च मे पातु जठरम् मधुसूदनः ओरो त्रिविक्रमः पातु हृदयम् पातु मे नरः श्रीधरः पातु कण्ठम् च हृषीकेशो मुखम् मम पद्मनाभस्तनौ पातु शीर्षम् दामोदरोऽवतु एवम् विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूता वेतालग्रहराक्षसात् पुनर्निर्निसत्प्रयतनेन ध्यानम् कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरः श्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वे चन्द्रप्रभो महान् उत्तरे हरधृग्विष्णुः पद्मकिञ्जलकमसन्निभः आग्नेय्यामरविन्दाक्षो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्याम् ज्वलनप्रभः वायव्याम् माधवो वज्री तरुणादित्यसन्निभः एशान्याम् पुण्डरीकाक्ष्यः श्रीधरः पट्टिषायुधः विद्युतप्रभो हृषीकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः स बाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः एवम् सर्वत्र निश्छिद्रम् नाम 12 पञ्जरम् प्रविष्टोऽहम् न मे किञ्चिद भयमस्ति कदाचन एवम् रक्ष्या विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरेर्मन्त्र वर्गेष्वेवम् विधिरमतः श्रीविष्णुकवचस्तोत्र शान्ताकारम् भुजगशयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगनसदृशम् मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनम् योगिभिर्ध्यानगम्यम् वन्दे विष्णुम् भवभयहरम् सर्वलोकैकनाथम् मेघश्यामम् पीतकौशेयवासम् श्रीवत्साङ्गम् कौस्तुभोद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकायताक्ष्यम् विष्णुम् वन्दे सर्वलोकैकनाथम् शशङ्खचक्रम् सकिरीटकुण्डलम् सपीतवस्त्रम् सरसेरुहेक्षणम् सहारवक्षस्थलशोभिकौस्तुभम् नमामि विष्णुम् शिरसा चतुर्भुजम् ॐ पूर्वतो माम् हरिः पातो पश्चात् श्रीः स दक्षिणे श्रीकृष्ण उत्तरे पातो श्रीगो विष्णुश्च सर्वशः ऊर्ध्वम् मे नन्दनी पातो अधस्तात् सारङ्भृत सदा पादौ पातु सरोजाङ्गे अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथ उरो पातु त्रिविक्रमः गुह्यम् पातु हृषीकेशः पृष्ठम् पातु ममाव्ययः पातु नाभिम् ममानन्तः कुक्ष्यम् राक्षसमर्दनः दामोदरो मे हृदयम् वक्ष्यः पातु नृकेशरी करौ मे कालियारातिः भुजो भक्तार्थिभञ्जनः कण्ठम् काराम्बुदश्यामः स्कन्धौ मे स्कन्समर्दनः नारायणो मे व्यान्नासाम् कर्णो मे च प्रभञ्जनः कपालम् पातु वैकुण्ठः जिह्वाम् पातु दयानिधिः हास्यम् दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः ध्रुवौ मे पातु भूमा च ललाटम् मे सदाच्युतः
मुखम् मे पातु गोविन्दः शिखाम् गरुडवाहनः माम् शेषसायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचग्निज्वरेभ्यो माम् आपदिभ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु माम् पुरुषोत्तमः इदम् श्रीविष्णुकवचम् सर्वमङ्गलदायकम् सर्वरोगप्रशमनम् सर्वशत्रुविनाशनम् एवम् जजापयत्तत्काले शात्परश्चाक्षरम् परम् त्रिसन्ध्यम् यः पठेच्छुद्धः सर्वत्र विजयी भवेत्। श्रीविष्णुमायास्तोत्र। नमो देव्यै महाकाल्यै देवक्यै च नमो नमः। महालक्ष्म्यै विष्णुमात्रे राधादेव्यै नमो नमः। रेवत्यै पुष्पवत्यै च स्वर्णवत्यै नमो नमः। कामाक्षायै च मायायै नमो मात्रे नमो नमः। महावातप्रभावेन महामेघवरेण च जलधाराभिरुग्राभिर्भयम् जातम् हि दारुणम् तस्माद्भयाद् भैरवे त्वमस्मान् सरक्ष किङ्करान्। तदा प्रसन्ना सा देवी जलम् शान्तम् तया कृताम् अथवा केशवाद्यैस्तो रक्षाम् कुर्यात् प्रयत्नतः। केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिम् पातु गोविन्दो गुह्यमेव च नाभिम् विष्णोश्च मे पातु जठरम् मधुसूदनः ओरो त्रिविक्रमः पातु हृदयम् पातु मे नरः श्रीधरः पातु कण्ठम् च हृषीकेशो मुखम् मम पद्मनाभस्तनौ पातु शीर्षम् दामोदरोऽवतु एवम् विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूता वेतालग्रहराक्षसात् पुनर्निर्निसत्प्रयतनेन ध्यानम् कुर्वन् समाहितः पुरस्तात् केशवः पातो चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरः श्यामो माधवस्तो गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वे चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकमसन्निभः आग्नेय्यामरविन्दाक्षो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्याम् ज्वलनप्रभः वायव्याम् माधवो वज्री तरुणादित्यसन्निभः एशान्याम् पुण्डरीकाक्षः श्रीधरः पट्टिषायुधः विद्युतप्रभो हृषीकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशुसमप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः स बाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः एवम् सर्वत्र निश्छिद्रम् नाम 12 पञ्जरम् प्रविष्टोऽहम् न मे किञ्चिद भयमस्ति कदाचन एवम् रक्ष्या विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरेर्मन्त्र वर्गेष्वेवम् विधिरमतः।